ఈ పీజీ పాఠశాలాयै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CHSSN मूर्ति अस्ति। परिभाषेन्दुशेखरे गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। सुबन्तयोरेव समासे व्याघ्री कच्छपी अश्वक्रीति इत्यत्र अनुपपत्ति प्रदर्शनम्, परिभाषायाः ज्ञापकत्व प्रदर्शनम्, धनक्रीता इति रूपस्य साधुत्व प्रदर्शनम्, परिभाषायाः अनित्यत्व अभाव प्रदर्शनम् इत्येवमाद्याः विचाराः अत्र प्रमुखतया प्रस्तूयन्ते। पूर्वस्मिन् पाठे विभक्तौ लिंगविशिष्टाग्रहणं, सूत्रे लिंगवचनमतन्त्रं, नैवयुक्तमन्यसदृशाधिकरणे तथा ह्यर्थावगतिः इति तिस्रः परिभाषाः विचारिताः। तत्र तृतीया परिभाषा आसीत् नैवयुक्तमन्यसदृशाधिकरणे तथा ह्यर्थावगतिः इति। सा च परिभाषा नै समाससम्बद्धा आसीत्। एवम् अत्र समासप्रसङ्गः आगतः। तत्र समासप्रसङ्गे सर्वत्र वस्तुतः समासः सुप्सुपा इत्यनेन सुबन्तस्य सुबन्तेन विहितः। यदि सर्वत्र सुबन्तस्य सुबन्तेनैव समासस्वीकारे क्वचित् स्थलेषु दोषाः प्राप्नुवन्ति। तत्र प्रथमतः व्याघ्री इत्यत्र दोषः प्राप्नोति इति ग्रन्थकर्तुः आशयः अस्ति। प्रथमतः व्याघ्री इति रूपं कथं भवति इति किञ्चित् परिशीलयामः। आङ्पूर्वक घ्राधातोः घ्रा गन्धोपादाने इति धातुः। तस्मात् आतश्चोपसर्गे इत्यनेन उपसर्गे आदन्ताद्धातोः कः भवति इत्यनेन कप्रत्ययः कृत्प्रत्ययः भवति। कप्रत्यये ककारस्य इत्संज्ञायां लोपः भवति। आ शिष्यते। घ्रा आ, आङ् घ्रा आ इति स्थिते अस्य प्रत्ययस्य कित्वात् आतोलोपयिति च इत्यनेन धातुघटक आकारस्य लोपः। लोपे सति घृ आ घ्रा आ आङ्पूर्वकः घ्राधातुः खलु, अतः आ घ्रा इति जाते। इदानीम् आघ्रा इत्यस्य वि इत्यनेन कुगतिप्रादयः इत्यनेन गतिसमासः। गतिसमासे सति वि आघ्रा समासे संहितायाः नित्यत्वात् यणादेशे सति व्याघ्रा इति भवति। इदानीं व्याघ्रा इति जातिवाचकः अस्ति, व्याघ्रत्वजातिवाचकः अस्ति व्याघ्रशब्दः। अतः जातेर स्त्री विषयादयोपधात्
इत्यनेन अत्र ङीष् ङीषि सति व्याघ्रा ई यस्येति च इत्यनेन अत्र इदानीं भसंज्ञा अस्ति। ङीष् प्रत्यये षकारस्य इत्संज्ञा ङकारस्य इत्संज्ञा तस्य लोपः इत्यनेन उभयोरपि लोपः ई इति भवति। व्याघ्र ई इति स्थिते इदानीम् अजादिप्रत्ययपरकत्वात् यचिभम् इत्यनेन भसंज्ञायां यस्येति च इत्यनेन अकारलोपे सति व्याघ्री इति भवति। इदानीं ङीषन्तस्य प्रातिपदिकसंज्ञायां प्रथमा विभक्ति एकवचने सुप्रत्यये व्याघ्री सु इति स्थिते हल्याभ्यो दीर्घात् श्रुतिस्य प्रोक्तं हल् इत्यनेन सुलोपे सति व्याघ्री इति रूपं भवति। इदानीम् अनुपपत्तिः का इति चेत् अत्र आघ्रा इति सुबन्तेन वी इत्यस्य समासः अत्र कर्तव्यः। तदानीम् आघ्रा इति जातिवाचकं नास्ति। जातिवाचकत्वाभावात् अदन्तत्वेन टापि सति इदानीं व्याघ्रा इति जातम्। इदानीं जातिवाचकत्वेपि अदन्तत्वाभावात् जातेरस्त्रीविषयादयोपधात् इत्यनेन ङीष् न प्राप्नोति। ङीष् न भवति चेत् व्याघ्रा इत्येव रूपं भवति। इष्टं रूपं व्याघ्री इति न सिद्ध्यति इति व्याघ्री इत्यत्र दोषः। व्याजिघ्रति इति व्याघ्री इत्यर्थः। तथैव कच्छपि इत्यत्रापि दोषः अस्ति इति प्रदर्श्यते। कच्छे पिबति इत्यर्थे अधिकरणे उपपदे पाधातोः सुपिस्थः इत्यत्र सुपीति योगविभागात् कप्रत्ययः। कप्रत्यये सति ककारस्य इत्संज्ञायाम् अकारः शिष्यते। तदानीं कच्छ पा आ इति स्थिते आतोलोपैटि च इत्यनेन अजाद्योः आर्धधातुकयोः किदिट्योः परयोः आतोलोपः स्यात् इत्यनेन आकारस्य लोपे सति प इति भवति। तदानीम् उपपदमतिङ् इत्यनेन उपपदसमासः। उपपदसमासे सति कच्छप इति जाते इदानीं कच्छपत्व जातिबोधकत्वेन जातेरस्त्रीविषयादयोपधात् इत्यनेन ङीषि सति कच्छप इ। इदानीं भसंज्ञाया सत्वात् यस्येति च इत्यनेन अकारस्य लोपे सति कच्छपु इ मेलने कच्छपि। इदानीं ञन्तत्वेन प्रातिपदिकसंज्ञायां सुबुत्पत्तौ कच्छपि सु इति स्थिते हल्याभ्यो दीर्घात् श्रुतिस्य प्रोक्तं हल् इत्यनेन सुलोपे सति कच्छपि इति रूपं भवति। अत्रापि इदानीं सुबन्तेन समासे सति कच्छप इति स्थिते तदानीम् अदन्तत्वात् अजाद्यतस्टाप् इत्यनेन टापि सति तदनन्तरम् उपपदसमासे सति तदा जातिवाचकत्वाभावात् ङीष् न भवति। अनन्तरं जातिवाचकत्वेपि अदन्तत्वाभावात् जातेरस्त्रीविषयादयोपधात् इत्यनेन ङीष् प्रत्ययः न स्यात्। तथा चेत् कच्छपि इति रूपं न सिद्ध्येत्। एवं सुबन्तस्य सुबन्तेन समासे सति कच्छपि इति रूपं न सिद्ध्यति इति अन्यः दोषः। तृतीयः दोषः अस्ति
అశ్వక్రీతి ఇది. అశ్వేన క్రీత అశ్వక్రీతి ఇది. అత్ర క్రీత ఇది క్రీ ధాతోః నిష్ఠా తప్రత్యయే క్రీత తప్రత్యయः కిత్ అతः కింగితి చైతి నిషేధాత్ గుణः న భవతి క్రీత इति भवति. अश्वेन क्रीता इत्यर्थे कर्तृकरणे कृता बहुलम इति सूत्रेण कर्तरि करणे या तृतीया सा कृदन्तेन समस्यते इत्यनेन समासः. सर्वत्रापि समास प्रकरणे सहसुपा इति सूत्रम् अनुवर्तते. अतः कर्तृकरणे कर्तरि या तृतीया करणे या तृतीया सा तृतीया कृदंत प्रकृतिक सुबन्तेन समस्यते इत्यर्थः वर्णनीयः. तथा चेत् प्रथमतः क्रीता इत्यस्य सुप्रत्ययः वक्तव्यः. तदानीं स्त्रीत्वविवक्षायाम् अदन्तत्वात् टापिसति क्रीता इति भवति. अश्वेन क्रीता इत्यत्र इदानीं समासः कृतः. तदनन्तरम् इदानीम् अश्वक्रीति इत्यस्य अश्वक्रीता इति जातम्. इदानीम् अदन्तत्वाभावात् क्रीतात् करणपूर्वात् इत्यनेन ङीष् प्रत्ययः न स्यात्. तथा चेत् अश्वक्रीति इति रूपं न सिद्ध्येत्. एवं रीत्या सर्वत्र सुबन्तस्य सुबन्तेन समासे व्याघ्री कच्छपी अश्वक्रीति एतेषु त्रिषु स्थलेषु व्याघ्रा कच्छपा अश्वक्रीता इति रूपाणि प्राप्नुवन्ति. अतः कथञ्चित् सुबन्तेन समासः एतेषु स्थलेषु न वक्तव्यः. तर्हि कथं समासः वक्तव्यः इति चेत् तदर्थम् एषा परिभाषा आरब्धा अस्ति. गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति. गतिकारक उपपदानां गतिश्च कारकञ्च उपपदञ्च गतिकारकोपपदानि तेषां गतिकारकोपपदानां गतिः कृदन्तेन सुबुत्पत्तेः पूर्वं समस्यते. कारकं सुबुत्पत्तेः पूर्वं कृदन्तेन समस्यते. उपपदं सुबुत्पत्तेः पूर्वं कृदन्तेन समस्यते. अतः अस्याः परिभाषायाः स्वीकारात् अत्र पूर्वं व्याघ्री इत्यत्र गतिसमासः यः स च समासः कृदन्तेनैव भवति इति बोध्यते. तथा चेत् इदानीम् आघ्रा इत्यस्य गति वि इत्यनेन समासे सति समासे संहितायाः नित्यत्वात् तत्र यणादेशे सति व्याघ्र इति जाते इदानीं जातिबोधकत्वात् टाप् प्राप्नोति ङीश्च प्राप्नोति. तदानीं टापं बाधित्वा ङीष् सति व्याघ्री इति रूपं सिद्ध्यति. एवमेव उपपदविषये कच्छपि इत्यत्रापि सुबुत्पत्तेः पूर्वम् उपपदसमासे सति तदानीं कच्छपरूपजातिबोधकत्वेन टापि प्राप्ते टापं बाधित्वा जातेरस्त्रीविषयादयोपदादित्यनेन ङीषि सति कच्छपि इति इष्टं रूपं सिद्ध्यति. एवमेव अश्वेन क्रीता इत्यत्र कर्तृकरणे कृता बहुलम् इति सूत्रेण करणकारकस्य सुबुत्पत्तेः पूर्वं कृदन्तेन समास इति स्वीकारात् करणवाची पूर्वपदम् अस्ति. क्रीतशब्दः अदन्तः अस्ति इति मत्वा
क्रीतात्करणपूर्वादित्यनेन ङीषि अश्वक्रीति इति इष्टानि रूपाणि सिद्ध्यन्ति। कृद्भिः इत्यत्र कृत् प्रत्ययः, अतः प्रत्ययग्रहणे तदन्तग्रहणम् इति परिभाषया कृदन्तेन इत्यर्थः बोध्यते। एवञ्च गतिकारक उपपदानां सुबुत्पत्तेः प्राक् कृदन्तेनैव समासः भवति इति परिभाषायाः स्वीकारात् व्याघ्री इत्यत्र गतिसमासः, कच्छपि इत्यत्र उपपदसमासः, अश्वक्रीति इत्यत्र कारकेन समासः अपि कृदन्तेनैव भवति इति ज्ञायते। परिभाषायाः ज्ञापकत्वं सम्प्रति प्रदर्श्यते। अस्याः परिभाषायाः ज्ञापकमस्ति उपपदमतिङ् इति सूत्रस्थम् अतिङ्ग्रहणम्। उपपदमतिङ् इति सूत्रस्य अर्थः सिद्धान्तकौमुद्याम् एवं वर्तते। उपपदं सुबन्तं समर्थेन नित्यं समस्यते, अतिङन्तश्च अयं समासः। कुम्भं करोति कुम्भकारः, इह कुम्भा अस्कार इति अलौकिक विग्रहवाक्यम् इति। अत्र सूत्रे अतिङ् इति पदं वर्तते। प्रत्ययग्रहण परिभाषया तदन्तग्रहणम्, एवञ्च अतिङन्तम् इति लभ्यते। मा भवान् भूत् इत्यत्र समासवारणाय अतिङ्ग्रहणं कृतम्। वस्तुतः अतिङ् इति पदमेव मास्तु। सुप्सुपा इति सूत्रात् सुपा इत्यनुवृत्तिं स्वीकृत्य उपपदं सुबन्तं समर्थेन सुबन्तेन नित्यं समस्यते इत्यर्थः स्वीक्रियते। उपपदं सुबन्तं समर्थेन सुबन्तेन नित्यं समस्यते इत्यर्थः स्वीक्रियते। अत्र मा भवान् भूत् इत्यत्र माङः माङिलुङु इति सूत्रे माङि इति सप्तमी निर्देशः अस्ति। अतः तत्रोपपदं सप्तमीस्थम् इत्यनेन उपपदसंज्ञा माङः विधीयते। एवञ्च मा भूत् इत्यत्र भूत् इत्यस्य सुबन्तत्वाभावादेव उपपदसमासः न भवति। एवं रीत्या अत्र समासवारणे सति तत्र समासवारणार्थं क्रियमाणम् अतिङ्ग्रहणं व्यर्थम्। अतः अत्र अतिङ्ग्रहणसामर्थ्यात् सुपा इत्यस्य अत्र अनुवृत्तिः नास्ति इति निश्चीयते। तदा सूत्रार्थः एवं भवति। उपपदं समर्थेन सह नित्यं समस्यते इति। तत्र समर्थम् अतिङन्तं नाम सुबन्तं कृदन्तं च भवितुमर्हति। समर्थम् अतिङन्तम् इति चेत् अतिङन्तभिन्नं सुबन्तं भवितुमर्हति, कृदन्तं च भवितुमर्हति। अतः उपपदमतिङ् इति सूत्रस्य अर्थः एवं भवति। उपपदं सुबन्तं समर्थेन सुबन्तेन समर्थेन कृदन्तेन च नित्यं समस्यते इति। यदि सुबन्तस्य ग्रहणम् अभिलषितं तर्हि सुप्सुपा इत्यत एव तदनुवृत्तिः कर्तुं शक्या। तदेव उक्तं सिद्धान्तकौमुद्याम् अतिङ्ग्रहणं ज्ञापयति सुपा इत्येतन्नेहानुवर्तते इति। एवञ्च अवशिष्टम् अतिङन्तं कृदन्तमेव भवति। अतः उपपदं समर्थेन कृदन्तेन नित्यं समस्यते इत्यर्थः लभ्यते। इत्थम् उपपदस्य कृदन्तेन समासे अतिङ्ग्रहणं ज्ञापकं भवति। अतः
इदानीं परिभाषायाम् उपपदविषये उपपदमतिङ् इति सूत्रस्थम् अतिङ्ग्रहणं ज्ञापकं भवति। उपपदं कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इत्येवं रीत्या परिभाषायाम् एकः अंशः इदानीं लब्धः। ततः परं कुगतिप्रादयः इति सूत्रमस्ति। तत्र तेन सूत्रेण कुगतिप्रादयः समर्थेन नित्यं समस्यन्ते इति बोध्यते। कुत्सितः पुरुषः कुपुरुषः इति उदाहरणम्। अत्र सूत्रे उपपदमतिङ् इति उत्तरसूत्रात् अतिङ्ग्रहणस्य अपकर्षः क्रियते। यत्र पूर्वसूत्रात् उत्तरसूत्रं प्रति पदं स्वीक्रियते तादृशेषु स्थलेषु अनुवृत्तिः इति, यत्र उत्तरसूत्रात् पूर्वसूत्रं प्रति पदं स्वीक्रियते तदानीम् अपकर्षः इति शास्त्रे व्यवहारः अस्ति। अतः प्रकृते उपपदम् अतिङ् इति उत्तरसूत्रात् अत्र अतिङ्ग्रहणस्य कुगतिप्रादयः इति सूत्रे स्वीक्रियते, अतः अपकर्षः क्रियते इत्युच्यते। अत्र कुगतिप्रादयः इति सूत्रे गतिः इति योगविभागः क्रियते। एवञ्च गतयः समर्थेन अतिङन्तेन नित्यं समस्यन्ते इति सूत्रार्थः फलति। तच्च अतिङन्तं कृदन्तमेव भवति पूर्वोक्तरीत्या। तथा च गतयः समर्थेन कृदन्तेन नित्यं समस्यन्ते इति विभक्तसूत्रस्य गतिः इति सूत्रस्य अर्थः। इत्थं गतेः कृदन्तेनैव समासः भवति इति लभ्यते। एवं गतिविषये उपपदविषये कृदन्तेन समासे पाणिनेः सम्मतिः प्रदर्शिता। अनयोः द्वयोः मध्ये कारकांशः वर्तते। परिभाषायाः स्वरूपमेवं वर्तते खलु। गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति। एवं गत्युपपदयोः विषये कृदन्तेन समासः इति निश्चीयते। मध्ये कारकांशः अस्ति। अतः एकदेशानुमत्या सर्वानुमतिः इति न्यायेन कारकस्यापि कृदन्तेन समासः इति अङ्गीक्रियते। एवं रीत्या गति कारक उपपदानां कृदन्तेनैव समासः भवति सुबुत्पत्तेः प्राक् इति परिभाषायाः सिद्धिः भवति इति। तर्हि इदानीं गतिकारक उपपदानां कृदन्तेनैव समासः सुबुत्पत्तेः पूर्वम् इति निर्णयः कृतः। तर्हि तथैव कारकविषयेपि एकम् उदाहरणमपि प्रदर्शितम्। अश्वक्रीति इति रूपसिद्धिः इति। परं क्वचित् धनक्रीता इति प्रयोगः अपि दृश्यते। यथा रामायणे साहितस्य धनक्रीता इति प्रयोगः दृश्यते। यदि पूर्वोक्तरीत्या कृदन्तेनैव समासे सति क्रीतात् करणपूर्वात् इच्छनेन ङीषि सति धनक्रीति इति रूपेण भाव्यं। कथं धनक्रीता इति? अतः एषा परिभाषा अनित्या इत्युच्यते। अनित्यत्वात् क्वचित् सुबुत्पत्त्यनन्तरमपि समासः भवति। तेन साहितस्य धनक्रीता इति रूपसिद्धिरपि भवति इति। अस्याः परिभाषायाः अनित्यत्वे किं प्रमाणम्?
इति चेत् अनित्यत्वेपि अनित्यत्वे प्रमाणबोधकं सूत्रमपि वर्तते। तच्च सूत्रम् एतदस्ति। अंबांब गोभूमि सव्याप द्वित्रि कुशे कुशं क्वंगु मंजि पुंजि परमे बर्हिर्दिव्यग्निभ्यस्थः इति सूत्रम्। अस्मिन् सूत्रे गो भूमि द्वि त्रि कुशे कु एतेषां शब्दानां ग्रहणं ज्ञापकं भवति। अनेन सूत्रेण किं बोध्यते, सूत्रार्थः कः इति किंचित् परिशीलनीयं। विशिष्य सूत्रम् एतावद् बृहदस्ति, अतः पदच्छेदोऽपि किंचित् ज्ञातव्यः। अत्र अम्ब आम्ब गो भूमि सव्ये अप द्वि त्रि कुशे कु शंकु अंगु मंजि पुंजि परमे बर्हिस् दिवि अग्नि एतेषां द्वन्द्वः येभ्यः परस्य सस्य शस्यात् इति सूत्रार्थः। उदाहरणमेकं परिशीलयामः। सुबन्ते उपपदे ष्ठागतिनिवृत्तौ इति धातोः सुपिस्थः इति सूत्रेण कप्रत्ययः। ष्ठागतिनिवृत्तौ इति धातोः विद्यमान सकारस्य षकारस्य धात्वादेशः इत्यनेन षकारस्य सत्वं भवति। यदा षकारः सकारो जातः तदानीं ततः परं विद्यमान ठकारः ठकारः भवति। अतः स्था इति जायते। तस्य सुपिस्थः इत्यनेन कप्रत्ययः क्रियते। गवि तिष्ठति इत्यर्थे। इदानीम् एवमस्ति, सुबन्ते उपपदे गो स्था आ इत्यस्ति। इदानीं कप्रत्ययः कित् खलु, कित्वात् आतो लोपयिति च इत्यनेन आकारस्य लोपः। लोपे सति स्थ आ स्था। इदानीं कृदन्तेन उपपदस्य समासे गो स्था अनया परिभाषया उपपदस्य कृदन्तेन समासः इति खलु उक्तम्। अतः उपपदसमासे कृदन्तेन साकम् उपपदसमासे सति गोस्था इति जाते। अनेन सूत्रेण षत्वे गोष्ठ। इदानीं कृदन्तत्वेन प्रातिपदिकसंज्ञायां सुप्रत्यये ऋत्वे विसर्गे गोष्ठः इति रूपं भवति। यदि गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राक् सुबुत्पत्तेः इति परिभाषा नित्या स्यात् तदा उपपदस्य कृदन्तेनैव समासः भवति। समासे सति गो स्था इति स्थिते आदेशप्रत्ययोः इच्छनेनैव षत्वे सिद्धे अस्मिन् सूत्रे गो भूमि द्वि त्रि कुशे कु इति शब्दानां पाठः नावश्यकः। गतिकारकोपपदानां कृदन्तेन समासेपि गोस्था इत्यादिषु सात्पदाद्योः इति निषेधः प्रवर्तते एव। तथा हि पदाद्योः इत्यस्य पदस्य आदिः पदादिः इति षष्ठी समासः, पदादादिः पदादिः इति पंचमी समासो वा इति चेत् तत्र पदस्य आदिः पदादिः इति षष्ठी समासपक्षे तत्र सात्पदाद्योः इति निषेध अप्राप्तावपि पदादादिः पदादिः इति पंचमी समासे निषेधः प्राप्नोति। एवं कृदन्तेन समासे। अतः सिद्धान्तभूत पंचमी समासपक्षे
షత్వనిషేధే ప్రాప్తే తత్ర షత్వసిద్ధ్యర్థం తచ్చరితార్థం అతః ఏషా అనిత్యా న భవతి. గవాదిగ్రహణం తత్ర నియమార్థం భవతి. తేన హృదిస్థః ఇత్యాదౌ షత్వం న భవతి इति ग्रंथकर्तुः आशयः. धनक्रीता इत्यत्र तु अजादिगणे पाठात् टाप् धनक्रीता इति भवति. गोस्थः इति स्थिते आदेशप्रत्ययोः इच्छनेनैव षत्वे सिद्धे अस्मिन् सूत्रे गो भूमि द्वि त्रि कुशे कु इत्यादीनां शब्दानां पाठः नावश्यकः इति. इदानीम् अत्र शङ्का, अत्र इणःपरत्वेन विद्यमानानाम् एतेषां सर्वेषामपि आदेशप्रत्ययोः इच्छनेनैव षत्वे सिद्धे अत्र सूत्रे एतेषां ग्रहणं व्यर्थं. तद्व्यर्थीभूय एवं ज्ञापयति, एषा परिभाषा अनित्या इति ज्ञापयति. अनित्यत्वे सति अत्र इदानीं कृदन्तेन समासो न, सुबन्तेन समासः. सुबन्तेन समासश्चेत् अत्र सात्पदाद्योः इति निषेधात् षत्वम् अत्र न प्राप्नोति. अप्राप्ते तत्र षत्वसाधनार्थं एतेषां पाठः आवश्यकः इति. अतः अस्य परिभाषायाः अनित्यत्वात् अत्र न प्रवर्तते. अतः धनक्रीता इति प्रयोगः भवत्येव इति. तदुपरि इदानीं शङ्का क्रियते, अत्र सात्पदाद्योः इति सूत्रमेव न प्रवर्तते इति. निषेधः न प्रवर्तते. तथा हि सात्पदाद्योः इति सूत्रे पदाद्योः इति पदमस्ति. पदाद्योः इत्यस्य पदस्य आदिः पदादिः इति षष्ठीसमासः वक्तुं शक्यते. पदादादिः पदादिः इति पञ्चमीसमासोऽपि वक्तुं शक्यते. तत्र षष्ठीसमासपक्षे यदा कृदन्तेन समासः क्रियते तदानीं पदस्य आदिः अयं सकारः न भवति. अतः सात्पदाद्योः इति निषेधः न प्रवर्तते. परन्तु पदादादिः पदादिः इति पञ्चमीसमासे निषेधः प्राप्नोत्येव. अतः अनयोः द्वयोः पक्षयोः मध्ये कः पक्षः सिद्धान्तभूतः इति चेत् पञ्चमीसमासपक्षे एव सिद्धान्तभूतः इति भाष्यादिषु निश्चितमस्ति. अतः तस्मिन् पक्षे षत्वनिषेधे प्राप्ते तत्र षत्वसिद्ध्यर्थं तच्चरितार्थम्. अतः एषा अनित्या न भवति. गवादिग्रहणं नियमार्थं. तर्हि किमर्थं गवादिग्रहणम् इति चेत् गवादिग्रहणं नियमार्थं. तेन हृदिस्थः इत्यत्र षत्वं न भवति. अन्यथा अत्रापि षत्वं स्यात् इति ग्रन्थकर्तुः आशयः. तर्हि इदानीं धनक्रीता इति प्रयोगस्य का गतिः? यदि एषा परिभाषा नित्या स्यात् तदानीं धनक्रीति इत्येव भाव्यं खलु. कथं धनक्रीता इति चेत् अजादिगणे पाठात् अत्र टाप् प्रत्ययः भवति. धनक्रीता इति रूपमपि सिद्ध्यति इति. अत्र इदानीं केवलं षष्ठीसमासे केवलं कारकेन साकं यत्र समासः तत्र सर्वत्रापि सुबन्तेनैव समासः भवति इति. इदानीं कुम्भकारः इत्यादि स्थलेषु कारकस्यापि
कृदन्तेनेव समासः इति वक्तव्यम्। अत एव कुम्भकारः इत्यत्र षष्ठीसमासोऽपि सुबुत्पत्तेः पूर्वमेव प्रवर्तते। कुम्भकारः इति वस्तुतः उपपदसमासः अस्ति। तत्र यदि कारकसमासः कुम्भस्य कारः इति कर्तृकर्मणोः कृति इत्यनेन कर्मणि षष्ठीं कृत्वा कुम्भस्य कारः इति वक्तव्यं चेत् तदानीं कारकस्य कृदन्तेनेव समासः। कुम्भाङस् कार इत्येव अलौकिकविग्रहवाक्यम्। अत्र कृद्योगाच षष्ठी समस्यते इति वार्तिकेन समासः। इयम् इदानीं कर्मणि अत्र षष्ठी कृता खलु, अतः एषा कारकषष्ठी भवति इति कारणात् अयं षष्ठीसमासोऽपि सुबुत्पत्तेः पूर्वमेव भवति। अत्र षष्ठीसमासस्य वैकल्पिकत्वेन यदा षष्ठीसमासः न भवति तदानीं कुम्भस्य कारः इति वाक्यं तु न भवति, तदानीम् उपपदसमास एव भवति इत्युक्तम्। तत्र कारणम् उपपदसमासकृत एकार्थी भावः तत्र अस्ति। कुम्भं करोति कुम्भकारः इति उपपदसमासरूपमेव भवति। तथा च न तत्र षष्ठीसमास उपपदसमासयोः विशेषः इति भाष्यकाराणाम् आशयः। यदि कारकस्य कृदन्तेन समासः न भवति चेत् तदानीं षष्ठीसमास अभावे उपपदसमासः न भवति। यतोहि षष्ठीसमासः सुबन्तेन उपपदसमासः कृदन्तेन चेत् तदानीं षष्ठीसमास अभावपक्षे उपपदसमासः न प्रवर्तेत। अतः अनेन भाष्येण षष्ठीसमास उपपदसमासयोः तत्र षष्ठीसमास अभावपक्षे उपपदसमासः भवति इति वक्तुः भाष्यकारस्य आशयः अत्र षष्ठीसमासोऽपि सुबुत्पत्तेः पूर्वमेव इति। तत्र भाष्ये वार्तिकमेवं वर्तते, षष्ठीसमासात् उपपदसमासो विप्रतिषेधेन इति। षष्ठीसमास उपपदसमासयोः विप्रतिषेधविचारः कृतः। राज्ञः पुरुषः इत्यत्र षष्ठीसमासः चरितार्थः, तत्र उपपदसमासस्य प्राप्तिः नास्ति। स्तम्भे रमः इत्यत्र उपपदसमासः चरितार्थः, तत्र षष्ठीसमासस्य प्राप्तिः नास्ति। कुम्भकारः इत्यत्र उभयोः प्राप्तिः विद्यते, तदा विप्रतिषेधे परं कार्यम् इत्यनेन परत्वात् उपपदसमासः इति तेषाम् आशयः। यदि षष्ठीसमासः सुबुत्पत्त्यनन्तरमेव प्रवर्तेत तदा विप्रतिषेध असङ्गतिः। कारणम् उपपदसमासस्य सुबुत्पत्तेः पूर्वं प्रवृत्तिः, षष्ठीसमासस्य सुबुत्पत्त्यनन्तरं प्रवृत्तिः इति भेदे विप्रतिषेधः न घटते। अतः षष्ठीसमासोऽपि सुबुत्पत्तेः पूर्वमेव भवति इति निश्चीयते। तदनन्तरं भाष्ये अथवा विभाषा षष्ठीसमासः यदा न षष्ठीसमासः तदा उपपदसमासः इत्युक्त्वा तद्वार्तिकस्य प्रत्याख्यानं भगवता भाष्यकारेण कृतम्। यदि षष्ठीसमासः सुबुत्पत्त्यनन्तरमेव प्रवर्तेत तदा षष्ठीसमासप्रवृत्त्यनन्तरम् उपपदसमास एव न भवति। तदा भाष्यकारस्य प्रत्याख्यानवचनं सुतराम् असङ्गतं स्यात्। अनेन भाष्येणापि ज्ञायते षष्ठीसमासोऽपि सुबुत्पत्तेः पूर्वमेव भवति इति। ततोपि अग्रे भाष्ये न वा षष्ठीसमासाभावात् उपपदसमासः इति वर्तते।
अत्र भाष्यकारस्य अयम् आशयः भवति यत् उपपदसमासः सुबुत्पत्तेः पूर्वं प्रवर्तते, अतः अन्तरङ्गः भवति। षष्ठीसमासः सुबुत्पत्त्यनन्तरं प्रवर्तते, अतः बहिरङ्गः भवति इत्यभिप्रायेण वार्तिककारेण तथा उक्तम्। अतः तद्भाष्यं स्वीकृत्य सुबुत्पत्तेः पूर्वं षष्ठीसमासः इति कथं निश्चेतुं शक्यते इति चेत् उच्यते। षष्ठीसमासात् उपपदसमासो विप्रतिषेधेन इति एकं वार्तिकं, नवाषष्ठीसमासाभावात् उपपदसमासः इति द्वितीयं वार्तिकम्। अनयोः उभयोः प्रत्याख्यानपरमिदं भाष्यं वर्तते। अथवा विभाषा षष्ठीसमासः यदा न षष्ठीसमासः तदा उपपदसमास इति वचनम्। अतः अनेन भाष्येण उपपदसमासवत् षष्ठीसमासोऽपि सुबुत्पत्तेः पूर्वमेव भवति इत्येव भाष्यकाराणाम् आशयः। अतः षष्ठीसमासोऽपि सुबुत्पत्तेः पूर्वमेव प्रवर्तते इति ग्रन्थकर्तुः आशयः। कारकविभक्त्यन्तेन कृद्भिः समासमात्रं सुबुत्पत्तेः पूर्वमेव भवति इति इदानीं निरूप्यते। परिभाषायां सामान्यतः कारकपदोपादानेन कारकविभक्त्यन्तेन कृद्भिः समासमात्रं सुबुत्पत्तेः पूर्वमेव भवति इति लभ्यते। तेन कर्तृकरणे कृता बहुलम् इति सूत्रेण विहितस्य समासस्य सुबुत्पत्तेः पूर्वं प्रवृत्तिः कारकांशे प्रकृतपरिभाषायाः प्रयोजनम् इति मन्तव्यम्। अतः हरित्रातः नखभिन्नः इत्यत्र हरित्रात इत्येव अलौकिकविग्रहवाक्यं प्रदर्शनीयम्। एवमेव नखभिन्नः इत्यत्र नख भिस् भिन्न इत्येव अलौकिकविग्रहवाक्यं प्रदर्शनीयम्, न तु कदापि त्राता सु इति। एवं च कारकेन साकं समासे सति कृदन्तस्यैव उत्तरपदस्य प्रयोगः प्रदर्शनीयः, न तु सुबन्तः इति। कारकतद्विशेषयोः उपादानेव एषा प्रवर्तते इति केषाञ्चित् आशयः अस्ति, तदयुक्तम् इति ग्रन्थकारः अभिप्रैति। यथा कथञ्चित् कारकग्रहणेपि कथञ्चित् कारकत्वमाश्रित्य अस्याः परिभाषायाः प्रवृत्तिः भवति इति भाष्यकाराणाम् आशयः। अत एव गोपालिका इत्यत्र इत्थं सिद्ध्यति। तथा हि गाः पालयति इति गोपालः, कर्मण्यण् इत्यनेन अण् प्रत्ययः, गोपालः एव गोपालकः इति स्वार्थे तद्धितः कप्रत्ययः। गोपालकस्य स्त्री इत्यर्थे अदन्तत्वात् अजाद्यतस्टाप् इत्यनेन टाप् प्रत्ययः। ततः सुप्रत्यये प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इत्यनेन प्रत्ययस्थात् ककारात् पूर्वस्य अकारस्य इकारस्यात् आपि परे स आप सुपः परो न चेत् इत्यनेन इत्वं भवति। अत्र आपः सुपः परत्वाभावात्। अत्र गोपालकः इति रूपम् अन्यथापि साधयितुं शक्यते। पालयति इत्यर्थे ण्वुल्त्रचौ इत्यनेन ण्वुल् प्रत्ययः, युवोरणाकौ इत्यनेन वू इत्यस्य अकादेशः, पालकः इति भवति। गवां पालकः गोपालकः। गोपालकस्य स्त्री इत्यर्थे अदन्तत्वात् अजाद्यतस्टाप् इत्यनेन टाप् प्रत्ययः। अस्य गोपालकशब्दस्य नुलन्तत्वेन त्रिजकाभ्यां कर्तरी इत्यनेन कारकषष्ट्या समासः निषिद्धः।
अतः कर्मणः एव शेषत्वेन विवक्षायां शेषषष्ट्यन्तेन समासः कृतः। तदा अलौकिकविग्रहवाक्यम् एवं भवति गो आं पालक इति कृदन्तेनैव समासः। अतः प्रत्ययस्थात् कात् पूर्वः स्यात् इदाप्यशुभः इत्यनेन इत्वं सिद्ध्यति। शेषषष्ट्यापि अत्र वस्तुतः कारकत्वेन प्रकृतपरिभाषया सुबुत्पत्तेः पूर्वमेव समासप्रवृत्तेः। अन्यथा यदि सुबन्तेन समासश्चेत् तदानीम् आपः सुपः परत्वात् इत्वं न स्यात्। कारकविभक्त्यन्तमात्रस्य कृदन्तेन समासस्वीकारादेव पतञ्जलिः इति रूपं सिद्ध्यति। तथा हि अंजलेः पतितः इति लौकिकविग्रहे पंचम्यन्तस्य पतित इति कृदन्तेन मयूरव्यंसकादयश्च इत्यनेन समासः पुरुषोदरादित्वात् इत इत्यस्य लोपः। पत् इत्यस्य पूर्वप्रयोगः। पत् अंजलिः इति स्थिते तान्तस्य पदत्वाभावात् जस्त्वं न भवति पतंजलिः इति रूपं भवति। यथा विप्रतिषेधे परंकार्यम् इति सूत्रं विधिसूत्रैः साकम् एकवाक्यतां प्राप्य परशास्त्रस्य बलवत्वं बोधयित्वा लक्ष्याणि साधयति, न तथा इयं परिभाषा। एषा कारकस्य कृदन्तेन समासबोधकेषु सूत्रेषु व्यवस्थाम् उक्त्वा परंपरया लक्ष्यसाधकं भवति। अतः कारकतद्विशेषयोः उपादाने एव प्रवर्तते इत्यर्थः अत्र न लभ्यते। अतः कारकतद्विशेषयोः उपादाने एव एषा परिभाषा प्रवर्तते इति कथनं न युज्यते इति ग्रन्थकर्तुः आशयः। एवञ्च गतिकारक उपपदानां कृदन्तेनैव समासः सुबुत्पत्तेः पूर्वम् इत्येव सिद्धान्तः।